तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विसीदन्तम् इदं वाक्यम् उवाच मधुसूदन कुतस्त्वाकश्मलम् इदं विषमे समुपस्थितम् अनार्यजुष्टम् अस्वर्ग्यम् अकीर्तिकरम् अर्जुन क्लेब्यमास्मगमः पार्थ नैतत्त्वयि उपपद्यते क्षिद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप कथं भीष्मम् अहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रत्योत्स्यामि पूजार्हवरिसूदन गुरुन् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षं विहलोके हत्वार्थकामंस्तु गुरून् ह्यैव भुञ्जीय भोगान् रुद्रः प्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जीविष्यामस्तेव स्थिता प्रमुखे धार्तराष्ट्रा कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेता यच्छ्रेयस्यान् निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् यश्चोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमावतपक्तमृद्धं राज्यं सुराणामपि चाधिपत्यम् एवं उक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्यति गोविन्दम् उक्त्वा तूष्णीं बभूवः तं उवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विसीदन्तम् इदं वच असोच्यानन्वसोचस्व प्रज्ञावादांश्च भाषसे कथासून कथासूंश्च नानुशोचन्ति पण्डिता न त्वेवाहं जातुनासं न त्वं नेमे जनाधिप न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यदा देहे कौमारं यौवनं जरा तदा देहान्तरप्राप्तिर्धीरस्तत्र मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदा आगमापायनो नित्यास्तां तिक्षस्व भारत यं हि व्यत्यन्त्येते पुरुषं पुरुषर्षभा समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्ये भावो न भावो विद्यते सत उभयोरपि दृष्टोऽन्तस्तनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विधि येन सर्वम् इदं ततं विनाशम् अवियस्यास्य न कश्चित् कर्तुम् अर्हति अन्तवन्त इमे देह नित्यस्योक्तः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युज्यस्व भारत येनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् अभवत न विजानीतो नायं हन्ति न हन्यते न जायते मृते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अयो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं येनम् अजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वासंसि जीर्णानि यदा ध्याय नवानि रत्नानि नरोपराणि तदा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोचयति मारुता अच्युतोऽयम् अदाह्योऽयम् अक्लेद्यो शोषि एव च नित्यः सर्वगतस्थाणुर् अचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् उच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि।